रुचिरा प्रथमो भागः षष्ठ वर्गाय संस्कृत पाठ्यपुस्तकम् प्रवाचकः पाठकोपनाम राजीव नयनः सप्तमः पाठः बकस्य प्रतिकारः एकस्मिन् वने श्रीगालः बकः च निवसतः स्म तयोः मित्रता आसीत् एकदा प्रातः श्रीगालः बकम् अवदत् मित्र श्वः त्वं मया सह भोजनं कुरु श्रीगालस्य निमन्त्रणेन बकः प्रसन्नः अभवत् अग्रिमे दिने सः भोजनाय श्रीगालस्य निवासम् अगच्छत् कुटिलस्वभावः श्रीगालः स्थाल्यां बकाय क्षीरोदनम् अयच्छत् बकम् अवदत् च मित्र अस्मिन् पात्रे आवाम अधुना सहैव खादावः भोजनकाले बकस्य चञ्चुः स्थालितः भोजनग्रहणे समर्था न अभवत् अतः बकः केवलं क्षीरोदनम् अपश्यत् श्रीगालः तु सर्वं क्षीरोदनम् अभक्षयत् श्रीगालेन वञ्चितः बकः अचिन्तयत् यथा अनेन मया सह व्यवहारः कृतः तथा अहम् अपि तेन सह व्यवहरिष्यामि एवं चिन्तयित्वा सः श्रीगालम् अवदत् मित्र त्वम् अपि श्वः सायं मया सह भोजनं करिष्यसि बकस्य निमन्त्रणेन श्रीगालः प्रसन्नः अभवत् यदा श्रीगालः सायं बकस्य निवासं भोजनाय अगच्छत् तदा बकः संकीर्णमुखे कलशे क्षीरोदनम् अयच्छत् श्रीगालं च अवदत् मित्र आवाम अस्मिन् पात्रे सहैव भोजनं कुर्वः बकः कलशात् चञ्च्वा क्षीरोदनम् अखादत् परन्तु श्रीगालस्य मुखं कलशे न प्राविशत् अतः बकः सर्वं क्षीरोदनम् अखादत् श्रीगालः च केवलं ईर्ष्या अपश्यत् श्रीगालः बकं प्रति यादृशं व्यवहारम् अकरोत् बकः अपि श्रीगालं प्रति तादृशं व्यवहारं कृत्वा प्रतिकारम् अकरोत् उक्तमपि आत्मदुर्व्यवहारस्य फलं भवति दुःखदं तस्मात् सद्व्यवहर्तव्यं मानवेन सुखैषिणा आत्मदुर्व्यवहारस्य फलं भवति दुःखदं तस्मात् सद्व्यवहर्तव्यं मानवेन सुखैषिणा शब्दार्थः श्रीगालः स्यात् बकः बगुला आसीत् था एकदा एक बार अवदत् बोला श्वः आने वाला कल कुरु करो स्थाल्यां थाली में अयच्छत् दिया संकीर्ण मुखे संकुचित मुख वाले या तंग मुख वाले में सहैव सह एव साथ ही चंचुः चोंच स्थालीतः थाली से अपश्यत् देखता था देखती थी अभक्षयत् खाया खाई चिंतित्वा सोचकर प्रतिकारम बदला सद्व्यवहर्तव्यम अच्छा व्यवहार करना चाहिए सुखैषिणा सुख चाहने वालों के द्वारा उच्चारणम कुरुत यत्र यदा अपि अहर्निशम तत्र तदा अद्य अधुना कुत्र कदा श्वः एव अत्र एकदा यः कुतः अन्यत्र च प्रातः सायं